अथ सप्तपञ्चाशत् सर्गः। ततः सन्तप्तहृदयः स्मरन् निग्रहमात्मनः विनिश्वस्य कृतवैरो महात्मना स दक्षिणां दिशं गत्वा महिष्या सह राघव परमं घोरं विश्वामित्रो महत्तपः फलमूलाशनोदान्तः चकारसु महत्तपः अथास्य जज्ञिरे पुत्राः सत्यधर्मपरायणाः हव्यन्दो मधुष्यन्दो दृढनेत्रो महारथः पूर्णे वर्षसहस्रे तु ब्रह्मालोकपितामहः अब्रवीन्मधुरं वाक्यं विश्वामित्रं तपोधनम् जिता राजर्षि लोकास्ते तपसा कुशिकात्मजा अनेन तपसा त्वां तु राजर्षिरिति विद्महे एवमुक्त्वा महातेजाः जगामसः दैवतैः त्रिविष्टपं ब्रह्मलोकं लोकानां परमेश्वरः विश्वामित्रोऽपि तच्छ्रुत्वा ह्रिया किञ्चिदवाङ्मुखः दुःखेन महताविष्टः समन्युरिदमब्रवीत् तपश्च सुमहत् तप्तम् राजर्षिरिति मां विदुः देवास्सर्षिगणाः सर्वे नास्ति मन्ये तपः फलम् इति निश्चित्य मनसा भूय एव महातपाः तपश्चकारकाकुत्स्था परमं परमात्मवान् एतस्मिन्नेव काले तु सत्यवादी जितेन्द्रियः त्रिशङ्कुरिति विख्यातः इक्ष्वाकुकुलवर्धनः तस्य बुद्धिः समुत्पन्ना यजेयमिति राघव गच्छेयं सशरीरेण देवानां परमां
व्रतिम् स वसिष्ठं समाहूय कथयामास चिन्तितम् अशक्यमिति चाप्युक्तो वसिष्ठेन महात्मना प्रत्याख्यातो वसिष्ठेन स ययौ दक्षिणां दिशं ततस्तत्कर्म सिद्ध्यर्थम् पुत्रांस्तस्य गतो नृपः वासिष्ठा दीर्घतपसः तपो यत्र हिते पिरे त्रिशङ्कुः सुमहातेजाः शतं परमभास्वरम् वसिष्ठपुत्रान् ददृशे तप्यमानान् यशस्विनः सोऽभिगम्य महात्मानः सर्वानेव गुरोः सुतान् अभिवाद्यानुपूर्व्येण ह्रिया किञ्चिदवाङ्मुखः अब्रवीत्सु महाभागान् सर्वानेव कृताञ्जलिः शरणं वः प्रपद्येऽहम् शरण्यान् शरणागतः प्रत्याख्यातोऽस्मि भद्रं वो वसिष्ठेन महात्मना यष्टुकामो महायज्ञं तदनुज्ञातुमर्हत गुरुपुत्रानहं सर्वान् नमस्कृत्य प्रसादये शिरसा प्रणतो याचे ब्राह्मणान् तपसि स्थितान् ते मां भवन्तः सिद्ध्यर्थं याजयन्तु समाहिताः सशरीरो यथाहं हि देवलोकमवाप्नुयाम् प्रत्याख्यातो वसिष्ठेन गतिमन्यां तपोधनाः गुरुपुत्रान् ऋते सर्वान् नाहं पश्यामि काञ्चन इक्ष्वाकूणां हि सर्वेषां पुरोधाः परमागतिः पुरोधसस्तु विद्वांसः तारयन्ति सदा नृपान् तस्मादनन्तरं सर्वे भवन्तो दैवतं मम इत्यार्षे श्रीमद्रामायणे वाल्मीकीय आदिकाव्ये बालकाण्डे सप्तपञ्चाशत् सर्गः
अथ सप्तपञ्चाशत् सर्गः। ततः सन्तप्तहृदयः